नित्यभूषानिगमशिरसां निस्समोत्तुङ्गवार्ता कान्तो यस्याः कचविलुलितैः कामुकोमाल्यरत्नैः सुप्ता यस्याः श्रुतिसुभगया सुप्रभातधरित्री सैषा देवी सकलजननी सिञ्चितान्मामपाङ्गैः माता चेत् तुलसी पिता यदि तव श्रीविष्णुचित्तो महान् भ्राता चेद्यतिशेखर प्रियतमः श्रीरङ्गधामा यदि ज्ञातारस्तनया स्वदुक्तिसरसस्तन्येन संवर्धिता गोदादेवी कथं त्वमन्यमनिसं साधारणा श्रीरसी कल्पादौ हरिणा स्वयं जनहितां दृष्टेन सर्वात्मनां प्रोक्तं स्वस्य च कीर्तनं प्रपदनं स्वस्मै प्रसूनार्पणं सर्वेषां प्रकटं विधातुमनिसं श्रीधन्विनव्ये पुरे जातां वैदिकविष्णुचित्ततनयां गोदामुदारां स्तुमः आकूतस्य परिष्क्रियामनुपमामासेचनं चक्षुषो आनन्दस्य परम्परामनुगुणमारामशैलेसितुः तद्दोर्मध्यकिरीटकोटिखचितस्वोच्छिष्टकस्तूरिका माल्यामोदसमेधितात्मविभवं गोदामुदारां स्तुमः स्वोच्छिष्टमालिका बन्धगन्धबन्धुर जिष्णवे विष्णुचित्ततनूजायै गोदायै नित्यमङ्गलम् मादृसा किञ्चन त्राणबद्ध कङ्कणपाणये विष्णुचित्ततानुजायै गोदायै नित्यमङ्गलम् नित्याभूषानिगमशिरसां निस्समोत्तुङ्गवार्ता कान्तो यस्याः कचविलुलितैः कामुकोमाल्यरत्नैः सुप्ता यस्याः श्रुतिसुभगया सुप्रभातधरित्री सैषा देवी सकलजननी सिञ्चितान्मामपाङ्गैः माता चेत् तुलसी पिता यदि तव श्रीविष्णुचित्तो महान् भ्राता चेद्यतिशेखर प्रियतमः श्रीरङ्गधामा यदि ज्ञातारस्तनया स्वदुक्तिसरसस्तन्येन संवर्धिता गोदादेवी कथं त्वमन्यमनिसं साधारणा श्रीरसी कल्पादौ हरिणा स्वयं जनहितां दृष्टेन सर्वात्मनां प्रोक्तं स्वस्य च कीर्तनं प्रपदनं स्वस्मै प्रसूनार्पणं सर्वेषां प्रकटं विधातुमनिसं श्रीधन्विनव्ये पुरे जातां वैदिकविष्णुचित्ततनयां गोदामुदारां स्तुमः
परिष्क्रियामनुपमामासेचलं चक्षुषो आनन्दस्य परम्परामनुगुणमारामशैलेसितुः तद्दोर्मध्यकिरीटकोटिखचितस्वोच्छिष्टकस्तूरिका माल्यामोदसमेधितात्मविभवं गोदामुदारां स्तुमः स्वोच्छिष्टमालिका बन्धगन्धबन्धुर जिष्णवे विष्णुचित्ततनूजायै गोदायै नित्यमङ्गलम् मादृसा किञ्चन त्राणबद्ध कङ्कणपाणये विष्णुचित्ततानुजायै गोदायै नित्यमङ्गलम् नित्याभूषानिगमशिरसां निस्समोत्तुङ्गवार्ता कान्तो यस्याः कचविलुलितैः कामुकोमाल्यरत्नैः सुप्ता यस्याः श्रुतिसुभगया सुप्रभातधरित्री सैषा देवी सकलजननी सिञ्चितान्मामपाङ्गैः माता चेत् तुलसी पिता यदि तव श्रीविष्णुचित्तो महान् भ्राता चेद्यतिशेखर प्रियतमः श्रीरङ्गधामा यदि ज्ञातारस्तनया स्वदुक्तिसरसस्तन्येन संवर्धिता गोदादेवी कथं त्वमन्यमनिसं साधारणा श्रीरसी कल्पादौ हरिणा स्वयं जनहितं दृष्टेन सर्वात्मनां प्रोक्तं स्वस्य च कीर्तनं प्रपदनं स्वस्मै प्रसूनार्पणम् सर्वेषां प्रकटं विधातुमनिसं श्रीधन्विनव्ये पुरे जातां वैदिकविष्णुचित्ततनयां गोदामुदारां स्तुमः आकूतस्य परिष्क्रियामनुपमामासेचलं चक्षुषो आनन्दस्य परम्परामनुगुणमारामशैलेसितुः तद्दोर्मध्यकिरीटकोटिखचितस्वोच्छिष्टकस्तूरिका माल्यामोदसमेधितात्मविभवं गोदामुदारां स्तुमः स्वोच्छिष्टमालिका बन्धगन्धबन्धुर जिष्णवे विष्णुचित्ततनूजायै गोदायै नित्यमङ्गलम् मादृसा किञ्चन त्राणबद्ध कङ्कणपाणये विष्णुचित्ततानुजायै गोदायै नित्यमङ्गलम् नित्याभूषानिगमशिरसां निस्समोत्तुङ्गवार्ता
कचविलुलितैः कामुकोमाल्यरत्नैः सुप्ता यस्या श्रुतिसुभगया सुप्रभातधरित्री सैषा देवी सकलजननी सिञ्चितान्मामपाङ्गैः माता चेत् तुलसी पिता यदि तव श्रीविष्णुचित्तो महान् भ्राता चेद्यतिशेखर प्रियतमः श्रीरङ्गधामा यदि ज्ञातारस्तनया स्वदुक्तिसरसस्तन्येन संवर्धिता गोदादेवी कथं त्वमन्यमनिसं साधारणा श्रीरसी कल्पादौ हरिणा स्वयं जनहितं दृष्टेन सर्वात्मनां प्रोक्तं स्वस्य च कीर्तनं प्रपदनं स्वस्मै प्रसूनार्पणं सर्वेषां प्रकटं विधातुमनिसं श्रीधन्विनव्ये पुरे जातां वैदिकविष्णुचित्ततनयां गोदामुदारां स्तुमः आकूतस्य परिष्क्रियामनुपमामासेचनं चक्षुषो आनन्दस्य परम्परामनुगुणमारामशैलेसितुः तद्दोर्मध्यकिरीटकोटिखचितस्वोच्छिष्टकस्तूरिका माल्यामोदसमेधितात्मविभवं गोदामुदारां स्तुमः स्वोच्छिष्टमालिका बन्धगन्धबन्धुर जिष्णवे विष्णुचित्ततनूजायै गोदायै नित्यमङ्गलम् मादृशा किञ्चन त्राणबद्ध कङ्कणपाणये विष्णुचित्ततानुजायै गोदायै नित्यमङ्गलम् नित्याभूषा निगमशिरसां निस्समोत्तुङ्गवार्ता कान्तो यस्याः कचविलुलितैः कामुकोमाल्यरत्नैः सुप्ता यस्याः श्रुतिसुभगया सुप्रभातधरित्री सैषा देवी सकलजननी सिञ्चितान्मामपाङ्गैः माता चेत् तुलसी पिता यदि तव श्रीविष्णुचित्तो महान् भ्राता चेद्यतिशेखर प्रियतमः श्रीरङ्गधामा यदि ज्ञातारस्तनया स्वदुक्तिसरसस्तन्येन संवर्धिता गोदादेवी कथं त्वमन्यमनिसं साधारणा श्रीरसी कल्पादौ हरिणा स्वयं जनहितं दृष्टेन सर्वात्मनां प्रोक्तं स्वस्य च कीर्तनं प्रपदनं स्वस्मै प्रसूनार्पणं सर्वेषां प्रकटं विधातुमनिसं श्रीधन्विनव्ये पुरे जातां वैदिकविष्णुचित्ततनयां गोदामुदारां स्तुमः आकूतस्य परिष्क्रियामनुपमामासेचनं चक्षुषो
आनन्दस्य परम्परामनुगुणमारामशैलेसितुः तद्दोर्मध्यकिरीटकोटिखचितस्वोच्छिष्टकस्तूरिका माल्यामोदसमेधितात्मविभवं गोदामुदारां स्तुमः स्वोच्छिष्टमालिका बन्धगन्धबन्धुर जिष्णवे विष्णुचित्ततनूजायै गोदायै नित्यमङ्गलम् मादृसा किञ्चन त्राणबद्ध कङ्कणपाणये विष्णुचित्ततानुजायै गोदायै नित्यमङ्गलम् नित्याभूषानिगमशिरसां निस्समोत्तुङ्गवार्ता कान्तो यस्याः कचविलुलितैः कामुकोमाल्यरत्नैः सुप्ता यस्याः श्रुतिसुभगया सुप्रभातधरित्री सैषा देवी सकलजननी सिञ्चितान्मामपाङ्गैः माता चेत् तुलसी पिता यदि तव श्रीविष्णुचित्तो महान् भ्राता चेद्यतिशेखर प्रियतमः श्रीरङ्गधामा यदि ज्ञातारस्तनया स्वदुक्तिसरसस्तन्येन संवर्धिता गोदादेवी कथं त्वमन्यमनिसं साधारणा श्रीरसी कल्पादौ हरिणा स्वयं जनहितं दृष्टेन सर्वात्मनां प्रोक्तं स्वस्य च कीर्तनं प्रपदनं स्वस्मै प्रसूनार्पणं सर्वेषां प्रकटं विधातुमनिसं श्रीधन्विनव्ये पुरे जातां वैदिकविष्णुचित्ततनयां गोदामुदारां स्तुमः आकूतस्य परिष्क्रियामनुपमामासेचलं चक्षुषो आनन्दस्य परम्परामनुगुणमारामशैलेसितुः तद्दोर्मध्यकिरीटकोटिखचितस्वोच्छिष्टकस्तूरिका माल्यामोदसमेधितात्मविभवं गोदामुदारां स्तुमः स्वोच्छिष्टमालिका बन्धगन्धबन्धुर जिष्णवे विष्णुचित्ततनूजायै गोदायै नित्यमङ्गलम् मादृसा किञ्चन त्राणबद्ध कङ्कणपाणये विष्णुचित्ततानुजायै गोदायै नित्यमङ्गलम् नित्याभूषानिगमशिरसां निस्समोत्तुङ्गवार्ता कान्तो यस्य
कचविलुलितैः कामुकोमाल्यरत्नैः सुप्ता यस्या श्रुतिसुभगया सुप्रभातधरित्री सैषा देवी सकलजननी सिञ्चितान्मामपाङ्गैः माता चेत् तुलसी पिता यदि तव श्रीविष्णुचित्तो महान् भ्राता चेद्यतिशेखर प्रियतमः श्रीरङ्गधामा यदि ज्ञातारस्तनया स्वदुक्तिसरसस्तन्येन संवर्धिता गोदादेवी कथं त्वमन्यमनिसं साधारणा श्रीरसी कल्पादौ हरिणा स्वयं जनहितं दृष्टेन सर्वात्मनां प्रोक्तं स्वस्य च कीर्तनं प्रपदनं स्वस्मै प्रसूनार्पणं सर्वेषां प्रकटं विधातुमनिसं श्रीधन्विनव्ये पुरे जातां वैदिकविष्णुचित्ततनयां गोदामुदारां स्तुमः आकूतस्य परिष्क्रियामनुपमामासेचलं चक्षुषो आनन्दस्य परम्परामनुगुणमारामशैलेसितुः तद्दोर्मध्यकिरीटकोटिखचितस्वोच्छिष्टकस्तूरिका माल्यामोदसमेधितात्मविभवं गोदामुदारां स्तुमः स्वोच्छिष्टमालिका बन्धगन्धबन्धुर जिष्णवे विष्णुचित्ततनूजायै गोदायै नित्यमङ्गलम् मादृसा किञ्चन त्राणबद्ध कङ्कणपाणये विष्णुचित्ततानुजायै गोदायै नित्यमङ्गलम् नित्याभूषा निगमशिरसां निस्समोत्तुङ्गवार्ता कान्तो यस्या कचविलुलितैः कामुकोमाल्यरत्नैः सुप्ता यस्या श्रुतिसुभगया सुप्रभातधरित्री सैषा देवी सकलजननी सिञ्चितान्मामपाङ्गैः माता चेत् तुलसी पिता यदि तव श्रीविष्णुचित्तो महान् भ्राता चेद्यतिशेखर प्रियतमः श्रीरङ्गधामा यदि ज्ञातारस्तनया स्वदुक्तिसरसस्तन्येन संवर्धिता गोदादेवी कथं त्वमन्यमनिसं साधारणा श्रीरसी कल्पादौ हरिणा स्वयं जनहितं दृष्टेन सर्वात्मनां प्रोक्तं स्वस्य च कीर्तनं प्रपदनं स्वस्मै प्रसूनार्पणं सर्वेषां प्रकटं विधातुमनिसं श्रीधन्विनव्ये पुरे जातां वैदिकविष्णुचित्ततनयां गोदामुदारां स्तुमः आकूतस्य परिष्क्रियामनुपमामासेचलं चक्षुषो
आनन्दस्य परम्परामनुगुणमारामशैले सितुः तत्तोर्मध्यकिरीटकोटिखचितस्वोच्छिष्टकस्तूरिका माल्यामोदसमेधितात्मविभवं गोदामुदारां स्तुमः स्वोच्छिष्टमालिका बन्धगन्धबन्धुर जिष्णवे विष्णुचित्ततनूजायै गोदायै नित्यमङ्गलम् मादृसा किञ्चन त्राणबद्ध कङ्कणपाणये विष्णुचित्ततानुजायै गोदायै नित्यमङ्गलम् नित्याभूषानिगमशिरसां निस्समोत्तुङ्गवार्ता कान्तो यस्याः कचविलुलितैः कामुकोमाल्यरत्नैः सुप्ता यस्याः श्रुतिसुभगया सुप्रभातधरित्री सैषा देवी सकलजननी सिञ्चितान्मामपाङ्गैः माता चेत् तुलसी पिता यदि तव श्रीविष्णुचित्तो महान् भ्राता चेद्यतिशेखर प्रियतमः श्रीरङ्गधामा यदि ज्ञातारस्तनया स्वदुक्तिसरसस्तन्येन संवर्धिता गोदादेवी कथं त्वमन्यमनिसं साधारणा श्रीरसी कल्पादौ हरिणा स्वयं जनहितं दृष्टेन सर्वात्मनां प्रोक्तं स्वस्य च कीर्तनं प्रपदनं स्वस्मै प्रसूनार्पणं सर्वेषां प्रकटं विधातुमनिसं श्रीधन्विनव्ये पुरे जातां वैदिकविष्णुचित्ततनयां गोदामुदारां स्तुमः आकूतस्य परिष्क्रियामनुपमामासेचनं चक्षुषो आनन्दस्य परम्परामनुगुणमारामशैले सितुः तत्तोर्मध्यकिरीटकोटिखचितस्वोच्छिष्टकस्तूरिका माल्यामोदसमेधितात्मविभवं गोदामुदारां स्तुमः स्वोच्छिष्टमालिका बन्धगन्धबन्धुर जिष्णवे विष्णुचित्ततनूजायै गोदायै नित्यमङ्गलम् मादृसा किञ्चन त्राणबद्ध कङ्कणपाणये विष्णुचित्ततानुजायै गोदायै नित्यमङ्गलम् नित्याभूषानिगमशिरसां निस्समोत्तुङ्गवार्ता कान्तो यस्याः
कचविलुलितैः कामुकोमाल्यरत्नैः सुप्ता यस्याः श्रुतिसुभगया सुप्रभातधरित्री सैषा देवी सकलजननी सिञ्चितान्मामपाङ्गैः माता चेत् तुलसी पिता यदि तव श्रीविष्णुचित्तो महान् भ्राता चेद्यतिशेखर प्रियतमः श्रीरङ्गधामा यदि ज्ञातारस्तनया स्वदुक्तिसरसस्तन्येन संवर्धिता गोदादेवी कथं त्वमन्यमनिसं साधारणा श्रीरसी कल्पादौ हरिणा स्वयं जनहितां दृष्टेन सर्वात्मनां प्रोक्तं स्वस्य च कीर्तनं प्रपदनं स्वस्मै प्रसूनार्पणं सर्वेषां प्रकटं विधातुमनिसं श्रीधन्विनव्ये पुरे जातां वैदिकविष्णुचित्ततनया गोदामुदारां स्तुमः आकूतस्य परिष्क्रियामनुपमामासेचनं चक्षुषो आनन्दस्य परम्परामनुगुणमारामशैलेसितुः तद्दोर्मध्यकिरीटकोटिखचितस्वोच्छिष्टकस्तूरिका माल्यामोदसमेधितात्मविभवं गोदामुदारां स्तुमः स्वोच्छिष्टमालिका बन्धगन्धबन्धुर जिष्णवे विष्णुचित्ततनूजायै गोदायै नित्यमङ्गलम् मादृसा किञ्चन त्राणबद्ध कङ्कणपाणये विष्णुचित्ततानुजायै गोदायै नित्यमङ्गलम् नित्याभूषानिगमशिरसां निस्समोत्तुङ्गवार्ता कान्तो यस्याः कचविलुलितैः कामुकोमाल्यरत्नैः सुप्ता यस्याः श्रुतिसुभगया सुप्रभातधरित्री सैषा देवी सकलजननी सिञ्चितान्मामपाङ्गैः माता चेत् तुलसी पिता यदि तव श्रीविष्णुचित्तो महान् भ्राता चेद्यतिशेखर प्रियतमः श्रीरङ्गधामा यदि ज्ञातारस्तनया स्वदुक्तिसरसस्तन्येन संवर्धिता गोदादेवी कथं त्वमन्यमनिसं साधारणा श्रीरसी कल्पादौ हरिणा स्वयं जनहितां दृष्टेन सर्वात्मनां प्रोक्तं स्वस्य च कीर्तनं प्रपदनं स्वस्मै प्रसूनार्पणं सर्वेषां प्रकटं विधातुमनिसं श्रीधन्विनव्ये पुरे जातां वैदिकविष्णुचित्ततनया गोदामुदारां स्तुमः आकूतस्य परिष्क्रियामनुपमामासेचनं चक्षुषो
आनन्दस्य परम्परामनुगुणमारामशैलेसितुः तद्दोर्मध्यकिरीटकोटिखचितस्वोच्छिष्टकस्तूरिका माल्यामोदसमेधितात्मविभवं गोदामुदारां स्तुमः स्वोच्छिष्टमालिका बन्धगन्धबन्धुर जिष्णवे विष्णुचित्ततनूजायै गोदायै नित्यमङ्गलम् मादृसा किञ्चन त्राणबद्ध कङ्कणपाणये विष्णुचित्ततानुजायै गोदायै नित्यमङ्गलम् नित्याभूषानिगमशिरसां निस्समोत्तुङ्गवार्ता कान्तो यस्याः कचविलुलितैः कामुकोमाल्यरत्नैः सुप्ता यस्याः श्रुतिसुभगया सुप्रभातधरित्री सैषा देवी सकलजननी सिञ्चितान्मामपाङ्गैः माता चेत् तुलसी पिता यदि तव श्रीविष्णुचित्तो महान् भ्राता चेद्यतिशेखर प्रियतमः श्रीरङ्गधामा यदि ज्ञातारस्तनया स्वदुक्तिसरसस्तन्येन संवर्धिता गोदादेवी कथं त्वमन्यमनिसं साधारणा श्रीरसी कल्पादौ हरिणा स्वयं जनहितां दृष्टेन सर्वात्मनां प्रोक्तं स्वस्य च कीर्तनं प्रपदनं स्वस्मै प्रसूनार्पणं सर्वेषां प्रकटं विधातुमनिसं श्रीधन्विनव्ये पुरे जातां वैदिकविष्णुचित्ततनयां गोदामुदारां स्तुमः आकूतस्य परिष्क्रियामनुपमामासेचनं चक्षुषो आनन्दस्य परम्परामनुगुणमारामशैलेसितुः तद्दोर्मध्यकिरीटकोटिखचितस्वोच्छिष्टकस्तूरिका माल्यामोदसमेधितात्मविभवं गोदामुदारां स्तुमः स्वोच्छिष्टमालिका बन्धगन्धबन्धुर जिष्णवे विष्णुचित्ततनूजायै गोदायै नित्यमङ्गलम् मादृसा किञ्चन त्राणबद्ध कङ्कणपाणये विष्णुचित्ततानुजायै गोदायै नित्यमङ्गलम् नित्याभूषानिगमशिरसां निस्समोत्तुङ्गवार्ता कान्तो यस्याः
कचविलुलितैः कामुकोमाल्यरत्नैः सुप्ता यस्याः श्रुतिसुभगया सुप्रभातधरित्री सैषा देवी सकलजननी सिञ्चितान्मामपाङ्गैः माता चेत् तुलसी पिता यदि तव श्रीविष्णुचित्तो महान् भ्राता चेद्यतिशेखर प्रियतमः श्रीरङ्गधामा यदि ज्ञातारस्तनया स्वदुक्तिसरसस्तन्येन संवर्धिता गोदादेवी कथं त्वमन्यमनिसं साधारणा श्रीरसी कल्पादौ हरिणा स्वयं जनहितां दृष्टेन सर्वात्मनां प्रोक्तं स्वस्य च कीर्तनं प्रपदनं स्वस्मै प्रसूनार्पणं सर्वेषां प्रकटं विधातुमनिसं श्रीधन्विनव्ये पुरे जातां वैदिकविष्णुचित्ततनयां गोदामुदारां स्तुमः आकूतस्य परिष्क्रियामनुपमामासे चलं चक्षुषो आनन्दस्य परम्परामनुगुणमारामशैलेसितुः तद्दोर्मध्यकिरीटकोटिखचितस्वोच्छिष्टकस्तूरिका माल्यामोदसमेधितात्मविभवं गोदामुदारां स्तुमः स्वोच्छिष्टमालिका बन्धगन्धबन्धुर जिष्णवे विष्णुचित्ततनूजायै गोदायै नित्यमङ्गलम् मातृसा किञ्चन त्राणबद्ध कङ्कणपाणये विष्णुचित्ततानुजायै गोदायै नित्यमङ्गलम् नित्याभूषा निगमशिरसां निस्समोत्तुङ्गवार्ता कान्तो यस्याः कचविलुलितैः कामुकोमाल्यरत्नैः सुप्ता यस्याः श्रुतिसुभगया सुप्रभातधरित्री सैषा देवी सकलजननी सिञ्चितान्मामपाङ्गैः माता चेत् तुलसी पिता यदि तव श्रीविष्णुचित्तो महान् भ्राता चेद्यतिशेखर प्रियतमः श्रीरङ्गधामा यदि ज्ञातारस्तनया स्वदुक्तिसरसस्तन्येन संवर्धिता गोदादेवी कथं त्वमन्यमनिसं साधारणा श्रीरसी कल्पादौ हरिणा स्वयं जनहितां दृष्टेन सर्वात्मनां प्रोक्तं स्वस्य च कीर्तनं प्रपदनं स्वस्मै प्रसूनार्पणं सर्वेषां प्रकटं विधातुमनिसं श्रीधन्विनव्ये पुरे जातां वैदिकविष्णुचित्ततनयां गोदामुदारां स्तुमः आकूतस्य परिष्क्रियामनुपमामासे चलं चक्षुषो
आनन्दस्य परम्परामनुगुणमारामशैलेसितुः तद्दोर्मध्यकिरीटकोटिखचितस्वोच्छिष्टकस्तूरिका माल्यामोदसमेधितात्मविभवं गोदामुदारां स्तुमः स्वोच्छिष्टमालिका बन्धगन्धबन्धुर जिष्णवे विष्णुचित्ततनूजायै गोदायै नित्यमङ्गलम् मातृसा किञ्चन त्राणबद्ध कङ्कणपाणये विष्णुचित्ततानुजायै गोदायै नित्यमङ्गलम् नित्याभूषानिगमशिरसां निस्समोत्तुङ्गवार्ता कान्तो यस्याः कचविलुलितैः कामुकोमाल्यरत्नैः सुप्ता यस्याः श्रुतिसुभगया सुप्रभातधरित्री सैषा देवी सकलजननी सिञ्चितान्मामपाङ्गैः माता चेत् तुलसी पिता यदि तव श्रीविष्णुचित्तो महान् भ्राता चेद्यतिशेखर प्रियतमः श्रीरङ्गधामा यदि ज्ञातारस्तनया स्वदुक्तिसरसस्तन्येन संवर्धिता गोदादेवी कथं त्वमन्यमनिसं साधारणा श्रीरसी कल्पादौ हरिणा स्वयं जनहितं दृष्टेन सर्वात्मनां प्रोक्तं स्वस्य च कीर्तनं प्रपदनं स्वस्मै प्रसूनार्पणम् सर्वेषां प्रकटं विधातुमनिसं श्रीधन्विनव्ये पुरे जातां वैदिकविष्णुचित्ततनयां गोदामुदारां स्तुमः आकूतस्य परिष्क्रियामनुपमामासेचनं चक्षुषो आनन्दस्य परम्परामनुगुणमारामशैलेसितुः तद्दोर्मध्यकिरीटकोटिखचितस्वोच्छिष्टकस्तूरिका माल्यामोदसमेधितात्मविभवं गोदामुदारां स्तुमः स्वोच्छिष्टमालिका बन्धगन्धबन्धुर जिष्णवे विष्णुचित्ततनूजायै गोदायै नित्यमङ्गलम् मातृसा किञ्चन त्राणबद्ध कङ्कणपाणये विष्णुचित्ततानुजायै गोदायै नित्यमङ्गलम् नित्याभूषानिगमशिरसां निस्समोत्तुङ्गवार्ता कान्तो यस्याः
कचविलुलितैः कामुकोमाल्यरत्नैः सुप्ता यस्या श्रुतिसुभगया सुप्रभातधरित्री सैषा देवी सकलजननी सिञ्चितान्मामपाङ्गैः माता चेत् तुलसी पिता यदि तव श्रीविष्णुचित्तो महान् भ्राता चेद्यतिशेखर प्रियतमः श्रीरङ्गधामा यदि ज्ञातारस्तनया स्वदुक्तिसरसस्तन्येन संवर्धिता गोदादेवी कथं त्वमन्यमनिसं साधारणा श्रीरसी कल्पादौ हरिणा स्वयं जनहितं दृष्टेन सर्वात्मनां प्रोक्तं स्वस्य च कीर्तनं प्रपदनं स्वस्मै प्रसूनार्पणं सर्वेषां प्रकटं विधातुमनिसं श्रीधन्विनव्ये पुरे जातां वैदिकविष्णुचित्ततनयां गोदामुदारां स्तुमः आकूतस्य परिष्क्रियामनुपमामासेचनं चक्षुषो आनन्दस्य परम्परामनुगुणमारामशैलेसितुः तद्दोर्मध्यकिरीटकोटिखचितस्वोच्छिष्टकस्तूरिका माल्यामोदसमेधितात्मविभवं गोदामुदारां स्तुमः स्वोच्छिष्टमालिका बन्धगन्धबन्धुर जिष्णवे विष्णुचित्ततनूजायै गोदायै नित्यमङ्गलम् मादृशा किञ्चन त्राणबद्ध कङ्कणपाणये विष्णुचित्ततानुजायै गोदायै नित्यमङ्गलम् नित्याभूषा निगमशिरसां निस्समोत्तुङ्गवार्ता कान्तो यस्याः कचविलुलितैः कामुकोमाल्यरत्नैः सुप्ता यस्याः श्रुतिसुभगया सुप्रभातधरित्री सैषा देवी सकलजननी सिञ्चितान्मामपाङ्गैः माता चेत् तुलसी पिता यदि तव श्रीविष्णुचित्तो महान् भ्राता चेद्यतिशेखर प्रियतमः श्रीरङ्गधामा यदि ज्ञातारस्तनया स्वदुक्तिसरसस्तन्येन संवर्धिता गोदादेवी कथं त्वमन्यमनिसं साधारणा श्रीरसी कल्पादौ हरिणा स्वयं जनहितं दृष्टेन सर्वात्मनां प्रोक्तं स्वस्य च कीर्तनं प्रपदनं स्वस्मै प्रसूनार्पणं सर्वेषां प्रकटं विधातुमनिसं श्रीधन्विनव्ये पुरे जातां वैदिकविष्णुचित्ततनयां गोदामुदारां स्तुमः आकूतस्य परिष्क्रियामनुपमामासेचनं चक्षुषो
आनन्दस्य परम्परामनुगुणमारामशैलेसितुः तद्दोर्मध्यकिरीटकोटिखचितस्वोच्छिष्टकस्तूरिका माल्यामोदसमेधितात्मविभवं गोदामुदारां स्तुमः।